अरे भोः, कत्यागतानि दृष्टाङ्कान्यस्मिन्? भोः, निर्माणे दिनत्रयं, दृष्टान्तान्यपि त्रीणि। किं तत्र? कथ्यताम् प्रत्युत्पन्नमते। त्वं तु वायवे नमः। मृतः किल न कुक्कुटेन म्रियते, किन्तु तव साहाय्यमिच्छामि। किं विज्ञाप्यतां? न वक्तुं शक्यते तत्र किमपि। अत्र आगन्तव्यं भवता। क्व? तत्रैव यत्रावयोः प्रथमं मेलनं जातम्। मातृशिरस्थानं कुत्र? दक्षिणे वृक्षस्तर्हि वामत एव भवेत्। तत एव गच्छामि। उपरितो गच्छामि, स न मां पश्येत्। कथं जीवितस्त्वं? यदा कुक्कुटगोलकं वायुना सह मम पार्श्वमागतं तदा एव अहं तावत् अधोगतस्तेन जीवितोऽस्मि। परन्तु ममैवमस्यत् मे निःश्वासो भवति। वायुना तावत् सम्प्रति त्वं गच्छे, अहं चिन्तयामि। मारयितुमिच्छामि कुक्कुटं, किन्तु कथं? यथा स न जानीयात् यत् मया संवृत इति। किन्तु मारयितुं क्षमेऽहम्। न मारयितुं क्षमे।